अथ श्री महेश्वर पंचरत्नस्तोत्रम्। प्रातः स्मरामि परमेश्वर वक्त्रपद्मम्, फालाक्षिकीलपरिशोषित पञ्चबाणम्, भस्मत्रिपुण्ड्ररचितं फणिकुण्डलाढ्यम्, कुन्देन्दुचन्दनसुधारसमन्दहासम्। प्रातर्भजामि परमेश्वर बाहुदण्डान्, खट्वाङ्गशूलहरिणा हि पिनाकयुक्तान्, गौरीकपोलकुचरञ्जितपत्ररेखान्, सौवर्णकङ्कणमणिद्युतिभासमानान्। प्रातर्नमामि परमेश्वर पादपद्मम्, पद्मोद्भवामरमुनीन्द्रमनोनिवासम्, पद्माक्षनेत्रसरसीरुहपूजनीयम्, पद्माङ्कुशध्वजसरोरुहलाञ्छनाढ्यम्। प्रातः स्मरामि परमेश्वर पुण्यमूर्तिम्, कर्पूरकुन्दधवलं गजचर्मलेलम्, गङ्गाधरं धनकपर्दिविभासमानम्, कात्यायनीतनुविभूषितवामभागम्। प्रातः स्मरामि परमेश्वर पुण्यनाम, श्रेयःप्रदं सकलदुःखविनाशहेतुम्, संसारतापशमनं कलिकल्मषघ्नम्, गोकोटिदानफलदं स्मरणेन पुंसाम्। श्रीपञ्चरत्नानि महेश्वरस्य, भक्त्या पठेद्यः प्रयतः प्रभाते, आयुष्यमारोग्यमनेकभोगान्, प्राप्नोति कैवल्यपदं दुरापम्। प्रातः स्मरामि परमेश्वर वक्त्रपद्मम्, फालाक्षिकीलपरिशोषित पञ्चबाणम्, भस्मत्रिपुण्ड्ररचितं फणिकुण्डलाढ्यम्, कुन्देन्दुचन्दनसुधारसमन्दहासम्। प्रातर्भजामि परमेश्वर बाहुदण्डान्, खट्वाङ्गशूलहरिणा हि पिनाकयुक्तान्, गौरीकपोलकुचरञ्जितपत्ररेखान्, सौवर्णकङ्कणमणिद्युतिभासमानान्। प्रातर्नमामि परमेश्वर पादपद्मम्, पद्मोद्भवामरमुनीन्द्रमनोनिवासम्, पद्माक्षनेत्रसरसीरुहपूजनीयम्, पद्माङ्कुशध्वजसरोरुहलाञ्छनाढ्यम्। प्रातः स्मरामि परमेश्वर पुण्यमूर्तिम्, कर्पूरकुन्दधवलं गजचर्मलेलम्, गङ्गाधरं धनकपर्दिविभासमानम्, कात्यायनीतनुविभूषितवामभागम्। प्रातः स्मरामि परमेश्वर पुण्यनाम, श्रेयःप्रदं सकलदुःखविनाशहेतुम्, संसारतापशमनं कलिकल्मषघ्नम्, गोकोटिदानफलदं स्मरणेन पुंसाम्। श्रीपञ्चरत्नानि महेश्वरस्य, भक्त्या पठेद्यः प्रयतः प्रभाते, आयुष्यमारोग्यमनेकभोगान्, प्राप्नोति कैवल्यपदं दुरापम्। प्रातः स्मरामि परमेश्वर वक्त्रपद्मम्, फालाक्षिकीलपरिशोषित पञ्चबाणम्, भस्मत्रिपुण्ड्ररचितं फणिकुण्डलाढ्यम्, कुन्देन्दुचन्दनसुधारसमन्दहासम्। प्रातर्भजामि परमेश्वर बाहुदण्डान्, खट्वाङ्गशूलहरिणा हि पिनाकयुक्तान्, गौरीकपोलकुचरञ्जितपत्ररेखान्, सौवर्णकङ्कणमणिद्युतिभासमानान्। प्रातर्नमामि परमेश्वर पादपद्मम्, पद्मोद्भवामरमुनीन्द्रमनोनिवासम्, पद्माक्षनेत्रसरसीरुहपूजनीयम्,
पद्माङ्कुशध्वज सरोरुहलाञ्छनाढ्यम् प्रातः स्मरामि परमेश्वर पुण्यमूर्तिम् कर्पूरकुन्दधवलं गजचर्मलेनं गङ्गाधरं धनकपर्दिविभासमानं कात्यायनीतनुविभूषितवामभागम् प्रातः स्मरामि परमेश्वर पुण्यनाम श्रेयःप्रदं सकलदुःखविनाशहेतुम् संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसां श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुष्यमारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम् प्रातः स्मरामि परमेश्वर वक्त्रपद्मम् फालाक्षिकीलपरिशोषितपञ्चबाणम् भस्मत्रिपुण्ड्ररचितं फणिकुण्डलाढ्यम् कुन्देन्दुचन्दनसुधारसमन्दहासम् प्रातर्भजामि परमेश्वर बाहुदण्डान् खट्वाङ्गशूलहरिणा हि पिनाकयुक्तान् गौरीकपोलकुचरञ्जितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान् प्रातर्नमामि परमेश्वर पादपद्मम् पद्मोद्भवामरमुनीन्द्रमनोनिवासम् पद्माक्षनेत्रसरसीरुहपूजनीयम् पद्माङ्कुशध्वज सरोरुहलाञ्छनाढ्यम् प्रातः स्मरामि परमेश्वर पुण्यमूर्तिम् कर्पूरकुन्दधवलं गजचर्मलेनं गङ्गाधरं धनकपर्दिविभासमानं कात्यायनीतनुविभूषितवामभागम् प्रातः स्मरामि परमेश्वर पुण्यनाम श्रेयःप्रदं सकलदुःखविनाशहेतुम् संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसां श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुष्यमारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम् प्रातः स्मरामि परमेश्वर वक्त्रपद्मम् फालाक्षिकीलपरिशोषितपञ्चबाणम् भस्मत्रिपुण्ड्ररचितं फणिकुण्डलाढ्यम् कुन्देन्दुचन्दनसुधारसमन्दहासम् प्रातर्भजामि परमेश्वर बाहुदण्डान् खट्वाङ्गशूलहरिणा हि पिनाकयुक्तान् गौरीकपोलकुचरञ्जितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान् प्रातर्नमामि परमेश्वर पादपद्मम् पद्मोद्भवामरमुनीन्द्रमनोनिवासम् पद्माक्षनेत्रसरसीरुहपूजनीयम् पद्माङ्कुशध्वज सरोरुहलाञ्छनाढ्यम् प्रातः स्मरामि परमेश्वर पुण्यमूर्तिम् कर्पूरकुन्दधवलं गजचर्मलेनं गङ्गाधरं धनकपर्दिविभासमानं कात्यायनीतनुविभूषितवामभागम् प्रातः स्मरामि परमेश्वर पुण्यनाम श्रेयःप्रदं सकलदुःखविनाशहेतुम् संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसां श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुष्यमारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम् प्रातः स्मरामि परमेश्वर वक्त्रपद्मम्
फालाक्षिकीलपरिशोषितपञ्चबाणम् भस्मत्रिपुण्ड्ररचितं फणिकुण्डलाढ्यम् कुन्देन्दुचन्दनसुधारसमन्दहासम् प्रातर्भजामि परमेश्वर बाहुदण्डान् खट्वाङ्गशूलहरिणा हि पिनाकयुक्तान् गौरीकपोलकुचरञ्जितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान् प्रातर्नमामि परमेश्वर पादपद्मम् पद्मोद्भवामरमुनीन्द्रमनोनिवासम् पद्माक्षनेत्रसरसीरुहपूजनीयम् पद्माङ्कुशध्वजसरोरुहलाञ्छनाढ्यम् प्रातः स्मरामि परमेश्वर पुण्यमूर्तिम् कर्पूरकुन्दधवलं गजचर्मलेलम् गङ्गाधरं धनकपर्दिविभासमानम् कात्यायनीतनुविभूषितवामभागम् प्रातः स्मरामि परमेश्वर पुण्यनाम श्रेयःप्रदं सकलदुःखविनाशहेतुम् संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसां श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुष्यमारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम् प्रातः स्मरामि परमेश्वर वक्त्रपद्मम् फालाक्षिकीलपरिशोषितपञ्चबाणम् भस्मत्रिपुण्ड्ररचितं फणिकुण्डलाढ्यम् कुन्देन्दुचन्दनसुधारसमन्दहासम् प्रातर्भजामि परमेश्वर बाहुदण्डान् खट्वाङ्गशूलहरिणा हि पिनाकयुक्तान् गौरीकपोलकुचरञ्जितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान् प्रातर्नमामि परमेश्वर पादपद्मम् पद्मोद्भवामरमुनीन्द्रमनोनिवासम् पद्माक्षनेत्रसरसीरुहपूजनीयम् पद्माङ्कुशध्वजसरोरुहलाञ्छनाढ्यम् प्रातः स्मरामि परमेश्वर पुण्यमूर्तिम् कर्पूरकुन्दधवलं गजचर्मलेलम् गङ्गाधरं धनकपर्दिविभासमानम् कात्यायनीतनुविभूषितवामभागम् प्रातः स्मरामि परमेश्वर पुण्यनाम श्रेयःप्रदं सकलदुःखविनाशहेतुम् संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसां श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुष्यमारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम् प्रातः स्मरामि परमेश्वर वक्त्रपद्मम् फालाक्षिकीलपरिशोषितपञ्चबाणम् भस्मत्रिपुण्ड्ररचितं फणिकुण्डलाढ्यम् कुन्देन्दुचन्दनसुधारसमन्दहासम् प्रातर्भजामि परमेश्वर बाहुदण्डान् खट्वाङ्गशूलहरिणा हि पिनाकयुक्तान् गौरीकपोलकुचरञ्जितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान् प्रातर्नमामि परमेश्वर पादपद्मम् पद्मोद्भवामरमुनीन्द्रमनोनिवासम् पद्माक्षनेत्रसरसीरुहपूजनीयम् पद्माङ्कुशध्वजसरोरुहलाञ्छनाढ्यम् प्रातः स्मरामि परमेश्वर पुण्यमूर्तिम् कर्पूरकुन्दधवलं गजचर्मलेलम्
गंगाधरं धनकपर्दि भासमानं कात्यायनी तनुविभूषितवामभागम् प्रातः स्मरामि परमेश्वर पुण्यनाम श्रेयःप्रदं सकलदुःखविनाशहेतुं संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसां श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुष्यमारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम् प्रातः स्मरामि परमेश्वर वक्त्रपद्मं फालाक्षिकीलपरिशोषितपञ्चबाणं भस्मत्रिपुण्ड्ररचितं फणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासम् प्रातर्भजामि परमेश्वर बाहुदण्डान् खट्वाङ्गशूलहरिणा हि पिनाकयुक्तान् गौरीकपोलकुचरञ्जितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान् प्रातर्नमामि परमेश्वर पादपद्मं पद्मोद्भवामरमुनीन्द्रमनोनिवासं पद्माक्षनेत्रसरसीरुहपूजनीयं पद्माङ्कुशध्वजसरोरुहलाञ्छनाढ्यं प्रातः स्मरामि परमेश्वर पुण्यमूर्तिं कर्पूरकुन्दधवलं गजचर्मलेनं गंगाधरं धनकपर्दि भासमानं कात्यायनी तनुविभूषितवामभागम् प्रातः स्मरामि परमेश्वर पुण्यनाम श्रेयःप्रदं सकलदुःखविनाशहेतुं संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसां श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुष्यमारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम् इति श्रीमच्छङ्कराचार्यकृतं महेश्वर पञ्चरत्नं स्तोत्रम्।